भगवान् श्रीव्यासविरचित नवग्रहस्तोत्रम्। ॐ आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। ॐ जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। ॐ दधिशङ्खतुषाराभं क्षीरोधार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणम्। ॐ धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। ॐ प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सत्त्वगुणोपेतं तं बुधं प्रणमाम्यहम्। ॐ देवानां च ऋषीणां च गुरुकाञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिम्। ॐ हिमकुन्दमुनालाभं दैत्यानं परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। ॐ नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम्। ॐ अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। ॐ फलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। नरनारीनृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं। ग्रहनक्षत्रजाः पीडाः तस्कराग्निसमुद्भवाः ताः सर्वाः प्रश्नं यान्ति व्यासो ब्रूते न संशयः। इति व्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णं। नमस्ते, स्वस्ति।